विष्णोऽत्यक्षरमं पदं राजामीशोरहितो भरं श्रीराम वहन्त आहितः राजां पतिं राम राम धरते धरित्री राम वहतो महाजनमः नमो दिवे नमः पृथिव्ये रामे गोपाय एतभ्या सभासदः यावदकुरु सर्वमायुरुपासता महाभागवतजनेभ्यो नमः विष्णुं देवर्णं चतुर्भुजं धन्वदं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लक्ष्यं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः सकल कल्याण भाजनं यत्र जायते सर्वदा सर्वकार्येषु नास्ति देहाममङ्गलो भगवान् मङ्गलायतनं हरिः भक्तेषां जगत्तेषां कुतस्तेषां पराभवः आपदामपहर्तारं धातारं सर्वसम्पदां श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रतो सूत्राणामन्यक्लुप्तानां नेत्रं यच्चत्तरे कृतो आरागन पिता यच्च माता चापि हरिप्रिया लक्ष्मीनारायणाभ्यां नमः भगवतीत्यत्रिगस्यभ्यो नमः भगवता वीर्येण भगवतः कर्मणा भगवतानध्यातो भगवत्कर्म करिष्यामि अपक्रामं भूतानि विराजा प्रेतगुप्तका अपदर्पन्तगे भूतागे भूता भूतं स्थिताः आसनमन्त्रस्य सुतलच्छन्दः आसने विनियोगः मन्त्रधारियमान् देवि पवित्रं कुरुदासनो आसनस्य विशुद्ध्यर्थम् आत्मानं तं भजे हरिः योगासनाय नमः कूर्मासनाय नमः देवी गायत्री छन्दः प्राणायामे विनियोगः ओम भवः ओम कुवः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिरथमृतं ब्रह्म भूर्भुवः स्वरो गोविंद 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 श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्वेतपराह कल्पे वैवस्वमन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोर्दक्षिण दिग्भागे महानद्योर्मध्यदेशे
भगवदालये भगवत्सन्निधौ प्रभवास संवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे उत्तरायणे वसंत ऋतौ चैत्रमासे शुक्लपक्षे एकादश्यां सुविधौ वासरः आश्लेषा नक्षत्रयुक्तायां भौमवासरयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीपदक्षेत्राधिष्ठितस्य श्री सीता लक्ष्मण हनुमत् समेत श्री कोदंडराम स्वामिनः पट्टाभिषेक महोत्सव आख्यंचकर्मणि स्थलशुच्यर्थम द्रव्यशुच्यर्थम मंडपशुच्यर्थम सर्वोपनशुच्यर्थम वृच्यर्थम शांत्यर्थम अभ्युदयार्थं च सुपुण्याहं करिष्यन् आदौ निर्विघ्नेन परिसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये तदंगं कलशाराधनं करिष्ये ओम धारासुदप्तसुसमानदेशो परिपूर्णेशो अपोविघ्नन् प्रतिपादयत्ये गृणामि धत्तागं तुदिरगं तुधर्मा इदमापः शिवास्य पदमाश्चान्ता शान्ततमा शुभा पूता पूततमा पुण्यतमा मेद्या मेध्यतमा अमृतामृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं सर्वकारणो विश्वपादोद्भवं शुद्धं सर्वमङ्गलदायिना ब्रह्मणा समृतं यच्च मन्त्रभूतं स्वभावहो कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याता पञ्चगङ्गा प्रकीर्तिता कर्म विवादिनः समर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मसु पल्लवत्तजः तस्मात् कुम्भे प्रयामि सर्वदोषापनुत्तये जयादुरितं सर्वं पापं पीडां च मे वरुणस्य इदमासनौ आद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि औपचारिकस्नानं समर्पयामि लोकवस्तोत्तरीयाभरण अलङ्करणार्थं पुष्पाक्षतान् समर्पयामि गजेतसे नमः यादस्पतये नमः नानाविधपरिमलपत्रपुण्यपुष्पार्चनं समर्पयामि वरुणाय नमः धूपमाग्रापयामि वरुणाय नमः दीपं दर्शयामि वरुणाय नमः दीपं दर्शयामि वरुणाय नमः दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि कर्पूर नीराजनं दर्शयामि पराग विद्महे पारहत्ताय धीमहि तन्नो वरुण प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि करिष्यमाण कर्म निर्विघ्नेन परिसमाप्त्यर्थं आदौ विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं सकल विपद प्रौढधैर्यादिनादं मुद्राचक्रे करतलयुगे संगदण्डो ददानो मेघश्यामं स्वमणिमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेद्देवं विधिर्जं सूत्रवत् मंडले ओम विद्भक्ते नमावाहयामि शान्तमावाहयामि नमावाहयामि सूत्रवतीमावाहयामि नमावाहयामि सूत्रवती जया सहित श्री विश्वक्सेनाय नमः विश्वक्सेनाय नमः समर्पयामि विश्वक्सेनाय नमः समर्पयामि विश्वक्सेनाय नमः समर्पयामि विश्वक्सेनाय नमः पुष्पाणि समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः विद्यानुपायिने नमः सूत्रवत्यै नमः जयायै नमः सूत्रवतीतिगासगतत्रे विद्वक्सेनाय नमः नानाविध परिमलपत्र पुण्यपुष्पार्चनं समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि
विश्वक्सेनाय नमः दीपं दर्शयामि प्राज्योतिष्कदेवानां तेजस्य ततप्रभः भास्करो महातेजो दीपोऽयं प्रतिगृह्यता अर्घ्यं समर्पयामि आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि कर्पूरनीराजनं दर्शयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मान्नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां भुक्ते विघ्नानां प्रशमागता कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनम् ओम भवद्प्रणिज्ञातः पुण्यं पुण्यान् वाचयिष्ये वाच्यता कुरुष्व सुप्रोक्षित अस्तु प्रियता प्रियतां भगवतिः शाम्यन्तु शाम्यन्तु पापानि शाम्यन्तु ईतगः वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतगः वर्धन्त शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतगः वर्धन्तां शुभानि अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे सप्तदामभिः विष्णुर्विचक्रमे त्रेधानि दधे पदो त्रेपदा विचक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो प्रदानि पस्पते तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः तद्विप्रासो विपन्यवो जाग्रवागुं सत्समिन्दते परमं पद द्रविणसस्तुरस्य द्रविणोदासरस्य प्रियं ददे वीरवती मिषन्नो द्रविणोदाराजते दीर्घमायुः सविता पश्चातात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सर्वदादिं सवितानो रासदान् दीर्घमायुः नमो नमो भवति जायमानोन्नाङ्केतुरसा मे चक्रे देवेभ्यो दधात्यायन् मृजन्द्रमा स्थिरति दीर्घमायुः विद्युल्लयापदन्ते द्रविद्योर्परन्ते मे अप्याकाम्यानि दीर्घमायुः शतञ्जे एव त्रदा वर्धमानच्छदं मे एवन्ताच्छदमुपदल्ता रविन्द्राग्ने सविता बृहस्पतिस्य तायुषाभिषेमं पुनर्तुः अट्टो देवावतवत्सों ज्ञादच्छदत्रो देवी रुदरात्रविट्टा परस्तात् संवत्सरेण ममृतस्वस्ति हिरण्यर्वत्स हिरण्यचन्द्रकपान्नपाच्चेदु हिरण्यवर्णः पर्योने निधत्या हिरण्यया दधत्यन्नमस्मै ध्यामत्तोमोतनयामवाजमानो मन्त्रोत्तरदेहोपयातो भक्तं मधुगोष्पन्तरा भूतां सोऽस्मिनो काममुप्राजन्मा पुनरागा पुनर्नवाङ्गः सर्वं तेजक्षः सर्वमायुष्य देविन्द्रं दानाय चोदया विष्णुं सरस्वतीगौ सवितारञ्जमाजिनो आदित्यान् विष्णुं सूर्यं ब्रह्माणं च प्रजां पुष्टिं भूतिमस्माद् दत्तं दीर्घायुत्वाय प्रतिरदन्नायुः वसानाम दत्तमायन् भवन्ति सख्या समितामि तत्र मग्गभूतये वर्णानि स्वस्तये जातवेदो यशो अस्मादु देहि प्रजाभिरक्येमदत्तस्यास्मिनगं सुभद्रिणं वीरवन्तं गोमन्तकं रयन्नसते स्वस्ति जाताञ्जलिच्यमानाञ्चामृते सत्ये प्रतिष्ठिता देवेन्नामकस्वरित्रामनागतमस्रवन्ति मारुहेमा स्वस्तये जीतानिन्द्रो नेषदविदुरितानि विश्वा दक्षिणावन्तो अमृतं भजन्ते दक्षिणावन्त प्रतिरन्त आयुः तुष्टवागुं सस्तनो निर्विषेम देवहितं यदायुः तत्रासो यत्र वितरो भवन्ति मानो मध्यादीर्षितायुर्गन्तो
पितापुत्रः विश्वे देवादितिः पञ्चजना अतिर्जातमतिर्जनित्वो तदा वै सूर्योदयति यावत् तत्र सूर्यो गच्छेत् तावत् कुर्वेत यत्कारी स्यात् भूर्भुवस्वरम् अद्य मया पूर्वोक्त एवं गुण विषय विशिष्टायामस्यां सुपतितो अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीपदक्षेत्राधिष्ठितस्य श्री सीता लक्ष्मण हनुमत् समेत श्री कोदण्डरामस्वामिनः लोककल्याणार्थं क्रियमाण पट्टाभिषेक महोत्सवाख्यंचकर्मणि स्थल सुच्यर्थं द्रव्य सुच्यर्थं मंडप सुच्यर्थं सर्वोपण सुच्यर्थं पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु प्रतिरस्तार्क्ष्यो अरिष्टने विस्पत्तिनो बृहस्पतिर्दधातु ॐ भूः भूर्भुवस्सुवरो अद्य मया पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्यां सुपतितो अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीपदक्षेत्राधिष्ठितस्य श्री सीता लक्ष्मण हनुमत् समेत श्री कोदण्डरामस्वामिनः लोककल्याणार्थं क्रियमाणः पट्टाभिषेक महोत्सव आख्यंचकर्मणि स्थल सुच्यर्थं द्रव्य सुच्यर्थं मंडप सुच्यर्थं सर्वोपण सुच्यर्थं पुण्याहं स्वस्तिं भवन्तो ब्रुवन्तु कर्मणे स्वस्ति स्वस्तिं भवन्तो ब्रुवन्तु कर्मणे स्वस्ति स्वस्तिं भवन्तो ब्रुवन्तु कर्मणे स्वस्ति मित्रं देवं मित्रधेयन्नास्तु अनुराधान् अविषावर्तयन्तः देवे मदरदस्स वीरा त्रीणि वै देवानामृतानि चन्दागुं चित्रेण दवनानि त्रयैमे लोकाः वीरदेश लोकेषु प्रतिष्ठति ॐ भूः भूर्भुवस्सुवरो अद्य मया पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्यां सुपतितो अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीपदक्षेत्राधिष्ठितस्य श्री सीता लक्ष्मण हनुमत् समेत श्री कोदण्डरामस्वामिनः लोककल्याणार्थं क्रियमाण श्रीराम पट्टाभिषेक महोत्सवाख्यंचकर्मणि स्थल सुच्यर्थं द्रव्य सुच्यर्थं मंडप सुच्यर्थं सर्वोपण सुच्यर्थं पुण्याहं वृद्धिं भवन्तो ब्रुवन्तु कर्मरुध्यताम् वृद्धिं भवन्तो कर्मरुध्यताम् वृद्धिं भवन्तो कर्मरुध्यताम् समृद्धिः पुण्याहं समृद्धिः आपो इष्टामयोपवत्तान ऊर्जेतधातना योगस्य वतमोरसस्तस्य पादयते हरः तस्मारङ्गमामभोजस्य क्षयाय जिन्वदा हिरण्यवर्णास्तु जयः पावकायासु जातः कस्य भोजास्मिन्द्रः यासागं राजा वरुणो याति मध्ये सत्यान्नदे अभवत्यञ्जनानाम् यासां देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति शिवेन मा चक्षुषा पश्यता पश्चिवयातनवो मत्प्रजदत्वजं मे रस्वं प्रयतेरः वनददाहते यत्रेजिता वरुणेन तास्ये भगो समवल्कता अपकारग्रस्यन्दमाना अभिवरतमोहिको एको देवोऽप्यदिष्टस्यन्दमाना यथा वशो आपो भद्रागतमिदापासरग्निशोमो विप्रत्यापयित्ता आलिक्पस्यामितवा तृणोम्यामा घोषो गच्छति वाङ्गासा आपो इष्टामयोपवस्थानभूर्चेतधातना योगस्य वतमोरसस्तस्य भाजयते हनः अस्मारङ्गमामभो यस्य क्षयाय जिन्वः रुद्रयस्मान्तरिक्षे तस्वपृथिव्या सम्भव ब्रह्मवत्य समधि ब्रह्मवत्यथा यत्पा
पवित्रेण विदर्शनिः पुनन्तु मा देवजनाः पुनन्तु विस्मायवः पवित्रेण पुनाहि मा अग्ने कृत्वा कृतो गुम्रणो अग्ने विदतमन्तरा भाव्यां देवसवितः इदं ब्रह्म पुनीमहे इदभिः सम्पृतगोरसो वैश्वदेवी पुनदे देव्यागा यत्ते भक्ते तनवो वेदवृट्टा अनन्तस्य नमात्येषो एकस्यामपतिगौरीणा वैश्वानरो रश्मिभिर्मा पुनातो प्राणेन द्रोमयो भूः पृथिवी पजसा पजो हतावरी यज्ञे मा पुनीता वरिष्ठैर्देवमन्वभिः दक्षये पुनाहिमा येन देवा पुनता आपो दिव्यङ्गदः येन दिव्येन ब्रह्मणा ब्रह्म पुनीमहे यप्पावमाने रज्येति समृद्धगोरसो सर्वोपमस्नाति आवमानीर्योच्येति समृद्धगोरसो सर्वगो सभूतमस्नाति रगो सर्पिरमतो आवमानी त्वच्चयनी पयस्वती समृद्धोरसः ब्राह्मणे समृतगो हितो नीर्तिसन्तुनः इवं लोकमतो अमाम् समर्थयन्तुनः देवी देवैः समापृताः स्वस्तयनी कृतश्चुरः समृद्धोरसः ब्राह्मणे समृतगो हितो पवित्रेण आत्मानं पुनते सदा सदारेण आवमान्य पुनन्तु मा पवित्रो सरोद्यामगो हिरण्मयो ब्रह्मविदो वयो भूतं ब्रह्म पुनीमहे सोमस्वस्यावरुणस्य वीच्या जातवेदा मोर्जयं च पुनातु जातु यज्ञाय दैवी त्वत्तिरत्तुरः ऊर्ध्वञ्जिगातु भेदजो दुष्मने प्राच्यान्दिसि देवा ऋत्विजो मार्जयन्तः प्रदीच्यान्दिसि गुहा पशवो मार्जयन्तः ऊर्ध्वायान्दिसि यज्ञः संवत्सरो यज्ञवतिर्मार्जयन्तः अनोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽत्यजन्तो सप्त प्राणाः प्रभवन्ति तस्मात् अतश्च पुत्रा गिरयश्च सर्वे अस्मान् चिन्तन्ते सिन्धवः सर्वरूपाः करुणाय नमः वित्पत्सेनाय नमः पुनः पाठ्यमर्घ्यमाचमनीयं समर्पयामि करुणाय नमः वित्पत्सेनाय नमः सर्वोपचारान् समर्पयामि आसनं समर्पयामि अर्घ्यं समर्पयामि औपचारिक स्नानं समर्पयामि ओम शेषाय नमः अनंताय नमः पुण्यपुष्पार्चनं समर्पयामि गन्धमालेपयामि धूपमाग्रापयामि शेषाय नमः दिव्यधूपमाग्रापयामि शेषाय नमः दीपं दर्शयामि अर्घ्यं समर्पयामि
आचमनीयं समर्पयामि फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलं समर्पयामि कर्पूरनीराजनं दर्शयामि शेषाय नमः कर्पूरनीराजनं दर्शयामि कान्ताय कल्याणध्वजेन ध्वजेर्तिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् अद्विना भगवद्भक्तिदेव्यतिरनरवणः हस्तये वाजमवप्रवामहे सोमो स्वस्ति भवनस्य यत्पतिः आदित्यासो भवन्तु नः विश्वे देवानो अद्यास्पस्तये ईश्वरो मधुरग्निस्वस्तये देवा अवन्तभवस्पस्तये स्वस्ति मित्रावरुणास्पत्तिमध्ये रेवते इन्द्रश्चाग्निश्च स्वस्तिनो अधिते कृते स्वस्ति बन्धामनुचरेम सूर्या चन्द्रमसा विवा जानता सङ्घमेमहि स्वस्त्ययनन्तार्क्ष्यमरिष्टनेमि महद्भूतं वायुसं देवतानाम् अधुरग्नमिन्द्र जगन्तमस्तु बृहच्चदो नाम विवारुहेम अमोमजमाङ्गिरसङ्गयोऽन्तस्त्वत्यायत्रेयं मनसा जदार्क्ष्यो शरणं प्रपद्ये स्वस्तिनो भारेत् प्रभयन्नो अस्तु सुभगं सुभगं सर्वोपचारान् समर्पयामि वाद्यम् पूर्वोक्त एवं गुण विशेषण विशिष्टायामस्यां समेतो सीता लक्ष्मण हनुमत् परिवार समेत कोदंड रामचंद्र स्वामिनः पट्टाभिषेक महोत्सव कर्मणि सत्योंकुरार्पण कर्म करिष्ये पितरं मातरं च सजीवतिमावाहयामि पुरन्दरमावाहयामि इदमासनो सर्वमस्तस्तेन प्राणानां वायुना राजमावाहयामि मध्यस्थमावाहयामि इदमासनो एभ्यो न इन्द्रस्य विदोतविष्णुर्विश्वे देवा मुञ्चन्तु मनसस्पत्या समावाहयामि यादस्पतिमावाहयामि इदमासनो राहुलदानयो गच्छन्ति इच्छन्तो परिदाकृता यक्षराजमावाहयामि इदमासनो सूर्यं ब्रह्माणं च बृहस्पतिः यज्ञाङ्गमावाहयामि चन्द्रमावाहयामि देवताभ्यो नमः आसनं समर्पयामि अर्घ्यं समर्पयामि औपचारिक स्नानं समर्पयामि अलङ्करणार्थं पुष्पाणि समर्पयामि गन्धमालेपयामि धूपमाग्रापयामि दीपं दर्शयामि अर्घ्यं समर्पयामि आगमनीयं समर्पयामि फलोपहारं निवेदयामि गोट्मेलं ब्रह्मणे नमः
इमान् बीजान् वापयामि कोटलयः सम्वदन्ते सोमेन दहराग्ना ब्राह्मणस्तगुं राजन् पारयामसे नमस्यामि सर्वकामफलप्रदाम् कुर्वन्तु सबलं कर्म कुर्वन्तु सततं शुभम् आवाहितं गुरात्मदेवताभ्यो नमः नीराजनं दर्शयामि ॐ मङ्गलं कौसलेन्द्राय महनीयगुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् सर्वोपचारान् समर्पयामि
గోట్మేళం బృహస్పతిర్వృత్తః విమృతోమసి పురయేతు నస్వస్తిదా అభయంకరః మాం రక్షతు చక్రపూర్ధ్వం ధనుః పూర్వగం శక్తిర్దక్షిణమపరం గదోదీతే నందకోదస్తాద్ వాసుకిరంతరేష్పితేష్ట్రా విఘ్నో విఘ్ననీఢో ప్రధాదాదింద్రోపగాత్ దుఃఖాత్ యమో వరుణో విక్రమాత్ కుబేరోర్దక్షయాత్రీ సర్వాభ్యభూనాభ్యః సమ్యక్ సుమనసః సర్వే రక్షन्तు పద్మాద్యవక్షా పరమత్వ పుణ్య పద్మాజనిత్రీ పరమద్యవాతః లక్ష్మం సావిత్రం సయమాదదాన సావిత్రరూపం పరమం సు పుణ్యం విష్ణో పరమం పదకం సదా పద్యంతి ధూరగః దివైవ చక్షురాదతో తత్విప్రాతోపి పణ్యవో జాగృపాగుం సస్సమింధతి విష్ణోర్యత్ పరమం పదం రామాయ రామభద్రాయ రామచంద్రాయ వేధతి రఘునాథాయ నాథాయ సీతాయ పతయే నమః మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం అగ్నిర్నవ్వాదకృత్తికాః నక్షత్రం దేవమింద్రియం ఇరమాసాం విచక్షణం హవిరాసంజుహోతన యస్య భాంతిరస్మజో యస్య కేతవః యస్యేమా విశ్వా భువనాని సర్వా సకృత్తికాభిరభిసంవసానః అగ్నిర్నో దేవः సువితే దధాతు ప్రజాపతే రోహిణీ వేదుపత్నీ విశ్వరూపా బృహతి చిత్రభానుః సా నో యజ్ఞస్య సువితే దధాతు యథా జీవేమ శరదः సవీరాः రోహిణీ దేవ్యుదగాత్ పురస్తాత్ విశ్వరూపాణి ప్రతిమోదమానః ప్రజాపతిగం హవిషా వర్ధయంతి ప్రియా దేవానాముపయాతు యజ్ఞం సోమో రాజా మృగశీర్షేణ ఆగన్న
शिवन्नक्षत्रम् प्रियमस्य धाम आप्यायमानो बहुधा जनेषु रेदः प्रजायजमाने दधातु यत्ते नक्षत्रम् मृगशीरुषमस्ति प्रियगं राजन् प्रियतमम् प्रियाणाम् तस्मै ते सोमहविषा विधेम शन्नयेधिद्विपदे शञ्चतुष्पदे आर्द्रया रुद्रः प्रथमानयेति श्रेष्ठो देवानां पतिरग्निजानाम् नक्षत्रमस्य हविषा विधेम मानः प्रजागौरीरिषन्मोतवीरान् हेति रुद्रस्य परिणो वृणक्तो आर्द्रानक्षत्रञ्जुषतागं हविर्नः प्रमुञ्च मनो दुरितानि विश्वा अपाघजगं सन्नधतामरातिम् पुनर्नो देव्यतिरिस्पृणोतु पुनर्वसो नः पुनरेता यज्ञम् पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः एवान देव्यतिरनर्वा विश्वस्य भर्त्री जगतः प्रतिष्ठा पुनर्वसो हविषा वर्धयन्ति प्रियम् देवानामप्येदुपाथः बृहस्पतिः प्रथमम् जायमानः तिष्यन्नक्षत्रमभिसम्बभूव श्रेष्ठो देवानाम् प्रतनासु जिष्णुः दिशो न सर्वा अभयन्नो अस्तु तिष्यः पुरस्तादुदमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेतान्देशो अभयम् कृणुताम् सुवीर्यस्य पतयश्चामा इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षम् पृथिवीम् क्षियन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवम् देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि उपहूताः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमागमिष्ठाः स्वधाभिर्यज्ञम् प्रयदञ्जुषन्ताम् ये अग्निदग्धा येनग्निदग्धाः ये मल्लोकम् पितरः क्षियन्ति यागुश्च विद्मयागौ उचन प्रविद्मा मघासु यज्ञगौ सुकृतञ्जुषन्ताम् गवाम् पतिः फल्गुनी नामसि त्वम् तदर्यमन्वरुणमित्रचारु तन्त्वा वयगौ सनितारगौ सनीनाम् जीवा जीवन्तमुपसंविधेम येनेमा विश्वा भुवनानि सञ्जिता यस्य देवा अनुसंयन्ति चेतः अर्यमा राजा जरस्तु विस्मान्
फल्गुनीनामृषभोरोरवीति श्रेष्ठो देवानां भगवो भगासि तत्त्वाविदुः फल्गुनीस्तस्य वित्तार अस्मभ्यं क्षत्रमजरगुं सुवीर्यम् गोमदश्ववदुपसन्नु देहा भगो हदाता भगयित्प्रदाता भगो देवी फल्गुनीराविवेश भगस्तेतं रथवङ्गमेम यत्र देवैः सधमादं मदेम आयातु देवः सवितोपजातु हिरण्ययेन सुहृदारथेन वहनुहस्तगं सुभगं विद्मनाभसं प्रयच्छन्तं पपुरिं पुण्यमच्छ हस्तप्रयच्छत्वमृतं वसीजः दक्षिणेन प्रतिगृह्णीम एनत् दातारमद्य सविता विधेय यो नो हस्ताय प्रसुवाति यज्ञम् त्वष्टा नक्षत्रमध्येति चित्रा सुभगं संयुवतिगो रोचमानाम् निवेशयन्नमृता मर्त्यागुश्च रूपाणि पिगुंशन् भुवनानि विश्वा तन्नस्त्वष्टा तदु चित्रा विचष्टा तन्नक्षत्रं भूरिदा अस्तु मह्यम् तन्न प्रजां वीरवतीं सनोतु गोभिर्नो अश्वैः समनक्तु यज्ञम् वायुर्नक्षत्रमभ्येति निष्ट्याम् तिग्मशृङ्गोरुषभोरोरुवाणः समीरजन् भुवनामन्तरिष्वा अपद्वेषागुंसनुदतामरादीः तन्नो वायुस्तदुनिष्ट्या शृणोतु तन्नक्षत्रं भूरिदा अस्तु मह्यम् तन्नो देवासो अनुजानन्तु कामम् यथा तरे मधुरितानि विश्वा दूरमस्मच्छत्रवो यन्तु भीताः तदिन्द्राग्नि कृणतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्नि भुवनस्य गोपो विशोचः शत्रूनपबाधमानौ अपक्षुधन्नुदतामरादिम् पूर्णा पश्चादुदपूर्ण पुरस्तात् उन्मध्यतः पौर्णमासी जगाय तस्याम् देवा अधिसंवसन्तः उत्तमेनाकजमादयन्ताम् पृथ्वी सुवर्चाजुपतिः सजोषाः पौर्णमास्युदगाच्छोभमाना आप्यायन्ते दुरितानि विश्वा उरुन्दुहाय यजमानाय यज्ञम् अर्ध्यास्महवीर्नमसोपसद्य मित्रम् एवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदस्य वीराः चित्रम् नक्षत्रमुदगा पुरस्तात् अनुराधा सगिरिजत्वदन्ति तन्मित्रयेति पथिभिर्देवजानैः हिरण्यजैर्विददैरन्तरिक्षे इन्द्रो ज्येष्ठामनुनक्षत्रमेति तस्मिन् वृत्रम् वृत्रदूर्ये ततारा
तस्मिन् भयममृतम् दुहानाः क्षुधन्तरे मधुरितिन्दुरिष्टिम् पुरन्दराय वृषभाय धृष्णवे अषाढाय सहमानाय मीढुषे इन्द्राय ज्येष्ठमदमद्दुहाना पुरम् कृणोतु यजमानाय लोकम् मूलम् प्रजाम् वीरवतीम् विरेया पराच्चेतु निरुरिः परा च गोभिर्नक्षत्रम् पशुभिः समक्तम् अहर्भूयाद्यजमानाय मह्यम् अहन्नो अद्य सुविते दधातु मूलन्नक्षत्रमिति यद्वदन्ति पराचीम् वाचा निरृतिन्नुदामि शिवम् प्रजायी शिवमस्तु मह्यम् या दिव्या आपः पयसा सम्बभूवुः या अन्तरिक्षमुदपार्थिवीर्याः या सामषाढा अनुयन्ति कामम् तान आपश्यद्दुश्चो न भवन्तु याश्च गोप्या याश्च नाद्या समुद्रियाः याश्च वैशन्ति हृदप्राससेर्याः या सामषाढा मधुभक्षयन्ति तान आपश्यद्दुश्चो न भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः तदषाढा अभिसंयन्तु यज्ञम् तन्नक्षत्रम् प्रथताम् पशुभ्यः पुष्टिर्वृष्टिर्यजमानाय कल्पताम् शुभ्राः कन्यायुवतयः सुपेशसः कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवानुहविषा वर्धयन्ति अषाढाः काममुपयान्तु यज्ञम् यस्मिन् ब्रह्माभ्यजयत् सर्वमेतत् अमुञ्च लोकमिदमोच सर्वम् तन्नो नक्षत्रमभिजिद्विजित्य श्रियम् दधात्वहृणीयमानम् उभो लोकौ ब्रह्मणा सञ्जितेमौ तन्नो नक्षत्रमभिजिद्विजिष्टा तस्मिन् वयम् वृदनाः सञ्जयेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणाममृतस्य गोपाम् पुण्यामस्य उपशृणोमि वाचम् महीम् देवीम् विष्णुपत्नीमजूर्याम् प्रतीतिमेनागो हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीम् दिवम् पृथिवीमन्तरिक्षम् तच्छ्रोणैर्श्रव इच्छमाना पुण्यगुश्लोकम् यजमानाय कृण्वति अष्टो देवा वसवः सोम्यासः चतस्रो देवीरजराश्रविष्टाः ते यज्ञम् पान्तरजसः पुरस्तात् संवत्सरेण ममृदग् स्वस्ति यज्ञन्नः पान्तु वसवः पुरस्तात् दक्षिणतोऽभियन्तु श्रविष्ठाः पुण्यन्नक्षत्रमभिसंविशाम अरातिरघशकुंसागन् क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागोचरभिषग्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतगो सहस्रभेषजानि धत्तः यज्ञन्नो राजा वरुण उपयातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रगोंसरभिषग्जुषाणो दीर्घमायुः प्रतिरद्भेषजानि अज एकपादुकात् पुरस्तात्
విశ్వభూతాని ప్రతిమోదమానః తస్య దేవా ప్రసవయంతి సర్వే ప్రోష్ఠపదాసో అమృతస్య గోపాః విభ్రాజమానః సమిధాన ఉగ్రః ఆంతరిక్షమరుహత గంజాం భగం సూర్యం దేవమజమేకపాదం ప్రోష్ఠపదాసో అనుయంతి సర్వే అహిర్బుద్ధిజ ప్రథమానయేతి శ్రేష్ఠో దేవానాముతమానుషాణాం తం బ్రాహ్మణాః సోమ్యాసః ప్రోష్ఠపదాసో అభిరక్షन्ति సర్వే చత్వారయేకమభికర్మ దేవాః ప్రోష్ఠపదాస ఇతి యాన్ వదంతి ते बुद्धिजं परिषज्जग्स्तुवन्तः अहिगो रक्षन्ति नमसोपसृज्य భక్తులు అందరూ కూడా ఈ యొక్క సంకల్పాన్ని చెప్పవలసిందిగా కోరుచున్నాం. శ్రియః శ్రియః కాంతాయ కాంతాయ కళ్యాణ కళ్యాణ నిధయే నిధయే నిధయేర్తినాం నిధయేర్తినాం శ్రీవేంకట శ్రీవేంకట నివాసాయ నివాసాయ శ్రీనివాసాయ శ్రీనివాసాయ తే నమః తే నమః అస్యాం అస్యాం శుభతిదో శుభతిదౌ అస్య అస్య దేవదేవస్య దేవదేవస్య భగవతో భగవతో నారాయణస్య నారాయణస్య శ్రియపతేః శ్రియపతేః పురుషోత్తమస్య పురుషోత్తమస్య శ్రీ శ్రీ సీతా సీతా లక్ష్మణ లక్ష్మణ హనుమత్ హనుమత్ సమేత సమేత కోదండరామస్వామినః కోదండరామస్వామినః పట్టాభిషేక పట్టాభిషేక మహోత్సవం మహోత్సవం అస్య అస్య యజమానస్య యజమానస్య గృహస్థులందరూ కూడా మీ యొక్క గోత్రాన్ని చెప్పుకోండి. గోత్రోద్భవస్య నామధేయస్య పురుషులందరూ వాళ్ళ యొక్క పేరు చెప్పుకోండి. నారీమణులు ఎవరైనా ఉంటే వారి యొక్క భర్త పేరు చెప్పుకోండి. తరువాత ధర్మపత్ని పేరు చెప్పుకోవాలా. నామధేయస్య ధర్మపత్ని సమేతస్య మీ యొక్క సంతానము పేరు చెప్పుకోండి. సపుత్రకస్య సపుత్రికాయాః సపౌత్రకస్య సపౌత్రికాయాః
క్షేమ క్షేమ స్థైర్య స్థైర్య ధైర్య ధైర్య విజయ విజయ వీర్య వీర్య అభయ అభయ ఆయు ఆయు ఆరోగ్య ఆరోగ్య ఐశ్వర్య ఐశ్వర్య అభివృద్ధ్యర్థం అభివృద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామ్యమోక్ష కామ్యమోక్ష చతుర్విధ చతుర్విధ ఫల ఫల పురుషార్థ పురుషార్థ సిద్ధ్యర్థం సిద్ధ్యర్థం సర్వకార్య సర్వకార్య ఆనుకూల్యత ఆనుకూల్యత సిద్ధ్యర్థం సిద్ధ్యర్థం లోక లోక కళ్యాణార్థం కళ్యాణార్థం క్రియమాణ పట్టాభిషేక పట్టాభిషేక మహోత్సవాఖ్యంచ కర్మణి మహోత్సవ కర్మణి వైఘానస వైకానస భగవత్ భగవత్ శాస్త్రోక్త శాస్త్రోక్త మార్గేణ మార్గేణ ఆచార్యముఖేన ఆచార్యముఖేన అహం అహం కారయిష్యే కారయిష్యే సర్వం సర్వం శ్రీనివాసార్పణమస్తు శ్రీనివాసార్పణమస్తు. साङ्ग्रहण्यैश्चायजते इमां जनगागं गृह्णामीति द्वादशारत्नीरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जे भवति ऊर्ध्वै मुञ्जाः ऊर्ध्वमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्धै
సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జ్ఞానదపి జానతే సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం తేజోమసేజ ఆయత్ సంభూతం భూతం చిత్రకేతు ప్రభానాభ సంభాన జ్యోతిష్మాగుస్తేజస్మానాదవక్లుస్తపన్నభిదపన్న రోచనో రోచమాన శోభన శోభమాన కళ్యాణ